श्री श्यामला दण्डकम्। ध्यानम् माणिक्यवीणामुपलालयन्तीं मदालसां मञ्जुलवाग्विलासां माहेन्द्रनीलद्युतिकोमलाङ्गीं मातङ्गकन्यां मनसा स्मराडबिल्वाटवी मध्यकल्पद्रुमाकल्प कादम्बकान्तारवासप्रिये कृत्तिवासप्रिये सर्वलोकप्रिये साधरारब्धसङ्गीतसम्भावना सम्भ्रमालोल नीपस्रगाबद्धचूळीसनाधत्रिके सानुमत्पुत्रिके शेखरीभूतसीतां सुरेखामयूखावळी बद्धसुस्निग्धनीलालकश्रेणिशृङ्गारिते लोकसम्भाविते कामलीलाधनुस्सन्निभभ्रूलता पुष्पसन्दोह सन्देहकृल्लोचने वाक्सुधासेचने चारुगोरोचना पङ्ककेळीललामाभिरामे सुरामे रमे प्रोल्लसद्वालिका मौक्तिकश्रेणिका चन्द्रिका मण्डलोद्भासि लावण्यगण्डस्थलन्यस्तकस्तूरिकापत्र रेखासमुद्भूत सौरभ्य सम्भ्रान्त भृङ्गाङ्गना गीत सान्द्रीभवन्मन्द्रतन्त्रीस्वरे सुस्वरे भास्वरे वल्लकीवादन प्रक्रियालोलताळी दळाबद्ध ताटङ्कभूषा विशेषान्विते सिद्ध सम्मानिते दिव्यहालामदोद्वेलहेलालसच्चक्षुरान्दोलनश्री समाक्षिप्तकर्णैकनीलोत्पले पूरिताशेषलोकाभिवाञ्छाफले श्रीफले स्वेदबिन्दुल्लसत्पाललावण्यनिष्यन्द सन्दोह सन्देहकृन्नासिका मौक्तिके सर्वविश्वात्मिके कालिके मुग्धमन्दस्मितोदारवक्त्रस्फुरत्तूग कर्पूरताम्बूलखण्डोत्करे ज्ञानमुद्राकरे सर्वसम्पत्करे पद्मभास्वत्करे श्रीकरे कुन्दपुष्पद्युतिस्निग्धदन्तावळी निर्मलालोलकल्लोल सम्मेलनस्मेरशोणाधरे चारुवीणाधरे पक्वबिम्बाधरे सुललितनवयौवनारम्भचन्द्रोदयोद्वेल लावण्यदुग्धार्णवाविर्भवत्कम्बुबिम्भोक्तहृत्कन्धरे सत्कलामन्दिरे मन्धरे दिव्यरत्नप्रभाबन्धुरत्सन्नहारादिभूषा समुद्योतमानानवद्याङ्गशोभे शुभे रत्नकेयूररश्मिच्चटापल्लवप्रोल्लसद्दोर्लताराजिते योगिभिः पूजिते विश्वदिङ्मण्डलव्याप्तमाणिक्यतेजस्फुरत्कङ्कणालङ्कृते विभ्रमालङ्कृते साधकै सत्कृते वासरारम्भवेळा समुज्जृम्भमाणा रविन्दप्रतिद्वन्द्वि पाणिद्वये सन्ततोद्यद्वये अद्वये दिव्यरत्नोर्मिकादीतिस्तोमसन्ध्यायमानाङ्गुली पल्लवोद्यन्नभेन्दुप्रभामण्डले सन्नताखण्डले चित्प्रभामण्डले प्रोलसत्कुण्डले तारकाराजिनीकासहारावळि स्मेरचारुस्तनाभोगभारानमन्मध्यवल्लि वळिच्छेदवीची समुल्लास सन्दर्शिताकार सौन्दर्यरत्नाकरे वल्लकी भृत्करे किङ्कर श्रीकरे हेमकुम्भोपमोत्तुङ्गवक्षोजभारावनं रे त्रिलोकावनं रे। लसद्वृत्तगम्भीर नाभीसरस्थिरशैवालशङ्काकर श्यामरोमावळीभूषणे मञ्जुसम्भाषणे चारुसिञ्जत्कटीसूत्रनिर्भत्सितानङ्ग लीलाधनुस्सिञ्जिनीडम्बरे दिव्यरत्नाम्बरे पद्मरागोल्लसन्मेखलाभास्वरश्रोणिशोभाजितस्वर्णभूभृत्तले चन्द्रिकाशीतले विकसितनवकिंशुकाताम्रदिव्यांशुकच्छन्न चारूरुशोभापराभूतसिन्दूर शोणायमानेन्द्रमातङ्गहस्तार्गळे वैभवानर्गळे श्यामले कोमलस्निग्धनीलोपलोत्पादितानङ्गतूणीरशङ्काकरोदालजङ्घालते चारुलीलागते नम्रदिक्पाल सीमन्तिली कुन्तल स्निग्धनीलप्रभापुञ्ज सञ्जात दूर्वाङ्कुराशङ्क सारङ्ग संयोगरिङ्खन्नबेन्दुज्ज्वले प्रोज्ज्वले निर्मले प्रह्वदेवेश लक्ष्मीश दैत्येश यक्षेश भूतेश वागीश कोणेश वाय्वग्निकोटीरमाणिक्य संहृष्ट बाला तपोद्धाम लाक्षार तारुण्य लक्ष्मी गृहीताङ्घ्रिपद्मे सुपद्मे उमे सुरुचिरनवरत्नपीठस्थिते सुस्थिते रत्नपद्मासने रत्नसिंहासने शङ्खपद्मद्वयोपाश्रिते तत्र विघ्नेश दुर्गा वटुक्षेत्रपालैर्युते मत्तमातङ्गकन्यासमूहान्विते मञ्जुलामेनकाद्यङ्गनामानिते भैरवैरष्टभिर्वेष्टिते देवि वामादिभिः शक्तिभिः संस्मृते धात्रिलक्ष्यादिशक्त्यष्टकैः संयुते मातृकामण्डलैर्मण्डिते यक्षगन्धर्वसिद्धाङ्गनामण्डलैरर्चिते पञ्चबाणात्मिके पञ्चबाणेन रत्या च सम्भाविते प्रीतिभाजा वसन्ते सदानन्दिते भक्तिभाजां परं श्रेयसे कल्पसे छन्दसा मोजसा भ्राजसे गीतविद्या विनोदातितृष्णेन कृष्णेन सम्पूज्यसे भक्तिमच्चेतसा वेदसा स्तूयसे विश्वहृद्येन वाद्येन विद्याधरैर्गीयसे श्रवणहरण दक्षिणक्वाणया वीणया किन्नरैर्गीयसे यक्षगन्धर्वसिद्धाङ्गनामण्डलैरर्चसे सर्वसौभाग्यवाञ्छावतीभिर्वधूभिः सुराणां समाराध्यसे सर्वविद्याविशेषान्वितं चाटुगाधा समुच्चारणं कण्ठमाल्लोल सद्वर्णरेखान्वितं कोमलं श्यामलोदारपक्षद्वयं तुण्डशोभातिदूरी भवत्किं शुकं तं शुकं लालयन्ती परिक्रीडसे पाणिपद्मद्वयेनाक्षमालामपि स्फाटिकीं ज्ञानसारात्मकं पुस्तकं चाङ्कुशं पाशमाबिभ्रति येन संचिन्त्यसे तस्य वक्त्रान्तराद् गद्यपद्यात्मिका भारती निःसरे ध्येन वायावका भाकृतिर्भाव्यसे तस्य वस्या भवन्ति स्त्रियः पुरुषा येन वा शातकुम्भद्युतिर्भाव्यसे सोऽपि लक्ष्मीसहस्रै परिक्रीडसे किं न सिद्ध्येत्वपुः श्यामलं कोमलं चन्द्रचूडान्वितं तावकं ध्यायतः तस्य लीला सरोवारिधि तस्य केळीवनं नन्दनं तस्य भद्रासनं भूतलं तस्य गीर्देवता किङ्करी तस्य चाज्ञाकरी श्री स्वयं सर्वात्मिके सर्वतीर्थात्मिके सर्वतन्त्रात्मिके सर्वयन्त्रात्मिके सर्वमन्त्रात्मिके सर्वपीठात्मिके सर्वतत्त्वात्मिके सर्वविद्यात्मिके सर्वयोगात्मिके सर्वनादात्मिके सर्वशब्दात्मिके सर्वदीक्षात्मिके सर्वसर्वात्मिके सर्वमुद्रात्मिके सर्वशक्त्यात्मिके सर्ववर्णात्मिके सर्वगेहे। हे जगन्मातृके पाहि मां पाहि मां पाहि। तुभ्यं नमो देवी तुभ्यं नमो देवी तुभ्यं नमः। इति श्री कालिदासकृत श्री श्यामलादण्डकम्। జై శ్రీమన్నారాయణ. నేను మీ వాణి సత్యాన్ని శ్రీ విష్ణు పరివార్ ఛానల్ నుంచి. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే please like, share and subscribe. Thank you.